श्री श्रीजगदंबिका श्रीमद्देवी भागवत महापुराणम नवम महा स्कंध अथ तृतीय परिपूर्णतम श्रीकृष्ण और चिन्मयी राधा से प्रकट विराट रूप बालक का वर्णन श्रीनारायण उवाच अथडिम्भो जले तिष्ठन् यावद्वै ब्रह्मणो वयः तता सकाले सहसा द्विधा भूतो बभूवः तन्मध्ये श्वशुरेकश्च शतकोटिरभिप्रभः क्षणं रोरूयमालश्च स्तनान्धा पीडिताक्षुधा पितामात्रा परित्यक्तो जलमध्ये निराश्रयः ब्रह्माण्डासङ्ख्यनाथो वै ददर्शोर्ध्वमनाथवत् स्थूलास्थूलतमासोऽपि नाम्ना देवो महाविराट् परमाणुर्यथा सूक्ष्मात्परास्थूलात्तथाप्यसौ तेजसा षोडशांसोऽयं कृष्णस्य परमात्मना आधारा सर्वविश्वानां महाविष्णुश्च प्राकृतः प्रत्येकं लोमकूपेषु विश्वानि निखिलानि च अस्यापि तेषां सङ्ख्यां च कृष्णो वक्तुं न हि क्षमः सङ्ख्या चेत्रजसामस्ते विश्वानां न कदाचन ब्रह्म विष्णु शिवा तथा संख्या न विद्यते प्रतिविश्वेश ब्रह्म विष्णु शिवाधया पातालाद् ब्रह्म लोकांतम ब्रह्मांडं परिकीर्तितं ततूर्ध्वं च वैकुंठो ब्रह्म ब्रह्मांडात वैरेवसा ततूर्ध्वं च गोलोका पंचाशत कोटि योजना नित्य यथा कृष्णस्तथाप्यम सप्तदीपमिता पृथ्वी सप्त सागर संयुता उन पंचासत उपद उपद्वीपस द्वीपांश क्षेत्र सैलवान उन पंचासत उपद्वीपांश क्षेत्र सैलर सप्त स्वर्गलोक का ब्रह्मलोक समन विता पातालाने च ऊर्धम धराया भूर्लोको भुवर्लोकता परम तता परस्वर्लोको जनलोकथापर तता, तता परस्तपोलोक सत्यलोकथ पर तता परम ब्रह्म लोकस्तप्त कांचन सन्नी सर्व कृत्रिम चाह्याभ्यरमी चिंनाशे विनाश्चर्वाव जलबुद्दुद विश्वसंगमनक निगोलोक वैकुंठ प्रोक्तौ सस्वत्कृत्रिमौ प्रत्येकं लोमकूपेशो ब्रह्माण्डं परिनिश्चितम् एषां सङ्ख्यां न जानाति कृष्णोऽन्यस्यापिका कथा प्रत्येकं प्रति ब्रह्माण्डं ब्रह्मविष्णुशिवादया ब्रह्मभिष्णुशिवादया कोट्यासुराणां च सङ्ख्या सर्वत्र पुत्रका दिक्पाला दिक्पालानक्षत्राणि गृहादया भुवि वर्णाश्च चत्वारोऽप्यधो नागाश्चराचरा अत कालेऽत्र स विराट् ऊर्ध्वं दृष्ट्वा पुनः पुनः डिभ्यान्तरे च शून्यं च न द्वितीयं न किञ्चन चिन्तामवापछुद्युक्तरुरोध च पुनः पुनः ज्ञानं प्राप्य तदा दध्यौ कृष्टं परमपुरुषं ततो ददर्श तत्रैव नवीन नवीनजलदश्यामं द्विविजं पीतवाचम् सस्मित मुरलीहस्त भक्ता अनुग्रह कातरम जहा च बालकस्तुष्टो दृष्ट् ज जनकमीश्वर वरम तदा दद तस्म वरे सामयोचित मत्समो ज्ञान युक्त छुत्पिपा सावर्जित ब्रह्मांडासख्य निलो वत्सलया विवधि निष्कामो निर्भयच्चा वरदो भव जरा मृत्यु रोगशोका भव इत्युक्ता तस्य कर्णे स महामन्त्रं षडक्षरं त्रिकृत्वश्च वेदाङ्गप्रवरं परं प्रणवादि चतुर्थ्यन्तं कृष्ण इत्यक्षरद्वयं वह्निजायान्तमिष्टं च सर्वविघ्नहरं परं मन्त्रं दत्त्वा तदाहारं कल्पयामास वै विभो श्रूयतां तद्ब्रह्मपुत्र निबोध कथयामि ते प्रथिविश्वयन् नैवेद्यं ददाते ते वैष्णवो जनाः विषि विषयिणो विष्णु पंचदश से वै निर्गुणस्त्म सेपूर्णतम से नैवेद्य कृष्णस नि किंचि प्रयोजन यदा नैवेद्यम तस्म दैवायोजना सच खाद विराट तथा तमच मंत्रवरम दत्वा तमुवाच पुनर्बिभ वरम किमीष्ट ते तन्मे ब्रोहि कृष्णस्य वचनं श्रुत्वा तमुवाच विराट् विभो कृष्णं तं बालकस्तावद्वचनं समयोचितं बालक उवाच वरो मे त्वत्पदाम्भोजे भक्तिर्भवतु निश्चला सततं यावदायुर्वे छलं वा सुचिरं च वा त्वद्भक्तियुक्तलोकेऽस्मिन् जीवन्मुक्तश्च सन्ततं त्वद्भक्तिहीनो मूर्खश्च जीवन्नपि मृतो हि सा किं तज्जपेन तपसा य पूजने ब्रते ये पूजन न वृतन चोपवासेन पुण्यन तीर्थसया कृष्णभक्तिन से मूर्खस्य जीवनं वृथा येनात्मा जीवित तमे न ही मनते यदात्मा शरीरस्ती तब शक्ति संयुता तस्मिन् स्वतंत्रा सर्वशक्तया सच च महाभाग सर्वात्मा प्रकृति परा स्वेक्षा मयश्च सर्वाद्यो ब्रह्मज्योतिषनातना इत्युक्त्वा नारद उवाच कृष्णा प्रत्युक्तं मधुरां श्रुतिसुन्दरीं श्रीकृष्ण उवाच सुचिरं सुस्थिरं तिष्ठा यथाहं त्वं तथा भव ब्रह्मणुसङ्ख्यपाते च पातस्ते न भविष्यति हंसेन प्रति ब्रह्माण्डे त्वं च विराट् भव ब्रह्मा च विश्वसृष्टा भविष्यति लटा ललाटे ब्रह्मणश्चैव रुद्राश्चैकादशै वते शिवांशेन भविष्यन्ति सृष्टिसंहरणाय वै कालाग्निरुद्रस्तिष्विको विश्वसंहारकारकः पाता विष्णुश्च विषयी रुद्रांशेन भविष्यति मद्भक्तियुक्ता सततं भविष्यसि वरेण मे ध्यानेन कमनीयं मां नित्यं द्रक्षसि निश्चितं मातरं कमनीयां च मम भक्षस्थलस्थितां यामि लोकं तिष्ठवस् सेत्युक्त्वा सोऽन्तरधीयत गत्वा श्लोकं ब्रह्माण्डं शङ्करं समुवाचः सृष्टारं स्रष्टुमीशं च संहर्तुं चैवतक्षणं श्रीभगवानुवाच सृष्टिं स्रष्टुं गक्षवत्स नाभिपद्मोद्भवो भव महाविराटलोमकूपे क्षुद्रस्य च विधे शृणु गक्षवत्स महादेव ब्रह्मबालोद्भवो भव अंशे न महाभाग स्वयं चुचि तप इुक्त जगता विरराम विधेसुता जगाम ब्रह्म तम ना शिवच्च शिवदायक महाविराट लोमकूपे ब्रह्मांड छुद्रो बभूव च विराट क्षुद्रो विरा विराडंशेन सांप्रतम सयानो इवा तवासा शयानो जलत ईषद्घास्यासन्ना जनार्दनः तन्नाभिकमले ब्रह्मा बभूव कमलोद्भवः शम्भूय पद्मदण्डे च बभ्रामा युगलक्षकं नान्तं जगामदण्डस्य पद्मनालस्य पद्मजा नाभिजस्य च पद्मस्य चिन्तामापपिता तव स्वस्थानं पुनरागम्य दध्यौ कृष्णपदाम्भुजं ततो ददर्श क्षुद्रं तं ध्यानेन दिव्यचक्षुषा शयानं जल्पतल्पे च ब्रह्माण्डगोलकाप्लुते यल्लोमकूपे ब्रह्माण्डं तं च तत्परमेश्वरं श्रीकृष्णं चापि गोलोकं गोपगोपीशमन्वितं तं संस्तूयवरं प्राप तथा सृष्टिं चकारसा बभूवुर्ब्रह्मणा पुत्रा मानसा चनकादया ततो रुद्रकलाश्चापि शिवस्यैकादशस्मृता बभूवपाता विष्णुश्च छुद्रश्च वामपार्श्वता चतुर्भुजश्च भगवान् श्वेतद्वीपे शावसत् छुद्रशिनाभिपद्मे च ब्रह्माभिश्वं ससर्जः स्वर्गम मर्त्यंच पातालम त्रिलोक्यम चराचराम एवं सर्व लोमकूपे विश्व प्रत्येकमें प्रति विराट क्षुद्र विष्णु ब्रह्म विष्णुशिवादय कथित ब्रह्म कृष्ण संकीर्तनमें शुभ सुखदं मोक्षदं ब्रह्म किं भूया श्रोतुमीक्षसि जय जय श्रीमद्द्देवी भागवते महापुराणादचात्रीता नमस्क ब्रह्म महेश्वरादि देवतोत्पत्तिवर्णं नाम तृतीयोऽध्यायः अथ चतुर्थोऽध्यायः सरस्वतीकी पूजा विधान तथा कवच नारद उवाच श्रुतं सर्वं मया पूर्वं त्वत्प्रसादा शुधोपमम् अधुना प्रकृतीनां च व्यस्तं वर्णपूजनं कस्या कस्यापूजाकृतात् केन कथं मर्ते प्रचारिता केन वा पूजिता का वा, वा का वा स्तुता प्रभो तासा स्त्रोत्र च ध्यान च प्रभा चरित शुभ उवाच गणेश उच दुर्गा राधा लक्ष्मी सरस्वती सात्री चृष्टि विधौ प्रकृति पंचदा स्मृता आशा पूजा प्रसिद्धा चभा परभुता सुधोपम चरिम कारणम प्रकृत्यंसा कलायाश्च तासां च चरितं शुभं सर्वं वक्ष्यामि ते ब्रह्मं सावधानो निशामय कालीवसुन्धरा गङ्गा तुलसी मनसा निद्रा सुधा स्वाहा च दक्षिणा संक्षिप्तमासां चरितं पुण्यदं श्रुतिसुन्दरं जीवकर्मपिपाकं च तच्च वक्ष्यामि सुन्दरं दुर्गायाश्चैव राधाया विस्तीर्णं चरितं महत्तद्वत्पश्चात्र वक्ष्यामि सङ्क्षेपक्रमताशृणु आदव सरस्वती पूजा श्रीकृष्णन विनिता यसा मूर्खो भवति पंडिता आविर्भूतायी देवी कृष्णचिता कृष्णयोचिता इयेसा कामुख कामी सच विद्याय तद्भां सर्व सर्वरम ता मुच ही सत्यम पिणामी सुखावाह श्रीकृष्ण उवाच भजनारायण साधवी मदंस चुतर्भुज युवा सुंदर सर्वगुणयुक्त चमत्सम कामज्ञं कामिनीनां च तासां च कामपूर्वपूरकं कोटिकन्दर्पलावण्यं लीलालङ्कृतमीश्वरं कान्ते कान्तं च मां कृत्वा यदि स्थातुमिहक्षसि तत्तो बलवती राधा राधानभद्रं ते भविष्यति यो यस्माद्बलवान् वापि ततोऽन्यं रक्षितुं क्षमः कथं परां सा देति यदिश्वमनीश्वरः सर्वेषा सर्वशास्ताहं राधां बाधितुमक्षमा तेजसामत्समा साचारूपेण च गुणेन च प्राणाधिष्ठा त्रिदेवी सा प्राणास्त्यक्तुं च काक्षमा प्राणतोऽपि प्रिया पुत्रा वास्ति च कश्चन त्वं भद्रे गच्छ वैकुण्ठं तौ भद्रं भविष्यति पतिं तमीश्वरं कृत्वा सुचिरं सुखं लोभमोह मानहिंसा विवर्जिता तेजसा तत्समा त्वत्समालक्ष्मीरूपेण च गुणेन च तया साध तव प्रीत्या सुत्काला प्रयास्यति गौरव च हरस्तुल्य किष्यती द्वैरपी प्रीत पूजा महतीं गौरवान्विता माघश शुक्ल पंचम्या विद्यारंभे च सुंदरी मानवा मनवो देवा मुनीन्द्राश्च मुमुक्षवा बसवो योगिना सिद्धा गंधर्वराक्षसा मध्वरेण करिष्यन्ते कल्पे कल्पे लयावधि भक्तियुक्ताश्च भक्तुक्ता दत्वायचोपचारा चारा षोश कर्णशाखोक्तविधिना ध्यानेन स्तवर्णेन च जितेन्द्रियासंयताश्च घटे च पुस्तकेऽपि च कृत्वा सुवर्णगुटिकां गन्धचन्दनचर्चितां कवचं ते ग्रहीष्यन्ति कण्ठे वा दक्षिणे भुजे पठिष्यन्ति च विद्वांसा पूजाकाले च पूजिते इत्युक्त्वा पूजयामास तां देवीं सर्वपूजितां ततस्तत्पूजनं चक्रोर्ब्रह्मविष्णुशिवादया अनन्तश्चापि धर्मश्च मुनीन्द्राचनकादया सर्वे देवाश्च मुनयो नृपाश्च मानवादया बभूवपूजिता नित्यं सर्वलोकैः सरस्वती नारद उवाच पूजाविधानं कवचं ध्यानं चापि निरन्तरं पूजोपयुक्तं नैवेद्यं पुष्पं च चन्दनादिकं बदभिधविधां श्रेष्ठ श्रोतुं कौतूहलं मम वर्तते हृदये शश्वत् किमिदं श्रुतिसुन्दरं श्रीनारायण उवाच शृणारदवक्ष्यामि कर्णशाकोक्तपद्धतिं जगन्मातुः सरस्वत्या पूजाविधिसमन्वितां मागस्य शुक्ल विद्यारं बदिने पिचा पूर्वे ने पूर्वे ने समयम क्रत्ता तत्रा ने संयुता सोचे स्नाता नित्यक्रिया क्रत्ता गतम संस्ता पेभक्तिता स्वासाखोक्त विधाने ना तांत्रिके ना थवा पुना गणे संपूर्वम वैरचा ततो द्याता ब्रह्म बाय घटे ध ध्यान सोडसोपचारेण पूजय भृति पूजोपयुक्त नैवेद्यम येद निरूँ वक्षा सौम्य तत्कित यथाधी यथागम नवनीत दधीक्षे लाजाश्च तिललड्डुकम्क्षुमीक्षुरस शुक्ल वर्ण पक्वुढ़ मधु स्वस्तिक शर्करा शुक्लधान्यक्षतम्क्षत अक्षिन्नशुक्लधान्य पृथुक शुक्लमोद घृतसैन्धवसंयुक्तं भविष्यान्नं यथोदितं यवगोधूमचूर्णानां पिष्टकं घृतसंयुतं पिष्टकं स्वस्तिकक्ष्यापि पक्वरम्भाफलस्य च परमान्नं च सघृतं मिष्टान्नं च सुधोपमं नारिकेलं तदुदकं कशेरुं मूलमार्धकं पक्वरम्भाफलं चारुत्रिफलं बदरीफलं कालदेशोद्भवं चारुफलं शुक्लं च संस्कृतम् सुगन्धं शुक्लपुष्पं च सुगन्धं शुक्लचन्दनं नवीनं शुक्लवस्त्रं च शङ्खं च सुन्दरं वने मुनि माल्यं च शुक्लपुष्पाणां शुक्लहारं च भूषणं यादृशं च श्रुतौ ध्यानं प्रशस्यं श्रुतिसुन्दरं तन्निबोधमहाभागभ्रमभज्जनकारणं सरस्वतीं शुक्लवर्णां सस्मितां सुमनोहरां कोटिचन्दप्रभामुष्टपुष्टश्रीयुक्तविग्रहां वह्निशुद्धांशुकाधानां वीणापुस्तकधारिणीं रत्नसारेन्द्र निर्माण नवभूषण भूषितापूजिता सुरगण ब्रह्म विष्णुशिवादि वंदे भक्या वीता मुनीमुम वै एव ध्या च मूल नर्व द्वा विचक्षण संस्तूय कवचम धृत्वा प्रणमे दंडवदुवि येयमीष्टदेवी नित्यक्रिया मुने च चर्षाते सर्वेश पंचमी दिने सर्वोपयुक्तं मूलं च वैदिकाष्टक्षरापरः येषां येनोपदेशो वा तेषां च मूल एव च सरस्वती चतुर्थ्यन्तं वह्निजा यान्तमेव च लक्ष्मीमायादिकं चैव मन्त्रोऽयं कल्पपादपः पा। पुरानारायण पुरा नारायण पुरानारायणश्चेमं वाल्मीकाय कृपानिधिः प्रद्वौ जाह्नवीतीरे पुण्यक्षेत्रे च भारते भृगुर्दौ च शुक्राय पुष्करे सूर्यपर्वणि चन्द्रपर्वणिमारी मारीचो ददौ वाक्पतये मुदा भृगुश्चैव वा ददौ तुष्टो ब्रह्मावतिरिकाश्रमे आस्तिकस्य जरुजरत्कारुर्दौ क्षीरोदसन्निधौ विभाण्डको ददौ मेरौ ऋष्यशृङ्गाय धीमते शिवाकणादमुनये गौतमाय ददौ मुदा सूर्यश्च याज्ञवल्क्याय तथा कात्यायनाय च शेषापाणिनये चैव भरद्भारद्वाजाय धीमते ततौ साकट ततो सुतले सुते संसदी चतक्ष मंत्र सिद्धो भवेन्द्रृण सिद्धो हि कवचम भविकवचणु विप्रेन्द्र यदत्त ब्रह्मणपुरा विश्वसृष्टा विश्वजय भृगवे गंधमादनेगुर्वाच ब्रह्म विद्या ब्रह्म जानव सर्वज्ञ सर्वजनका सर्वे सर्वपूजिता सरस्वत्याश्च कवचं रोहि विश्वजयं प्रभो अयातयामं मन्त्राणां समूहसंयुतं परं ब्रह्मोवाच शृण्वत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिसारं श्रुतसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वै रासमण्डले अतीव गोपनीयं च कल्पवृक्षसमं परम् आश्रुता मंत्राण समूह सम यद्वा भगवान्शुरा सर्वदेशु पूजिता यदृत् पठनात् ब्रह्म बुद्धिमाश्च से बृहस्पति पठना धारणा वाग्मी कवीन्द्रो वाल्मीको मुनि मनुश्चैव मनुश्च्वृत् सर्वपूजिता कणादौ कड़ाद गौतमकंडी ने शकटायन ग्रंथम चकार यृत्ता दक्षाकायन स्वयं धृत्वाद विभाग च पुराणाखिला च चकार लीला लीलामेण कृष्णदीपा स्वयं सातता साताप्च वसी परसरा यद प्राप्त प्रापनाद ग्रंथ याग्ञव्यकार साष शृंगोभरद्वाजास्तिको देंथ जैगी सभ्योयाति धृत्वा सर्व पूजिता कवचा श्या विप्रेन्द्र ऋषिदेव प्रजापति स्वयं देवता शबिका सर्वार्थ साधने सर्वतपरज्ञान सर्वासाधन से कवितासुचर्वासु विनियोगा प्रकर्ति स्वाहा स् मे पाता श्री वग्देवताये स्वाह बाद ह्रीं सरस्वतवाहीोत्र पाँ निरतर ओं श्री ह्री भगवते सरस्वत स्वाह नेत्रयुग्म सदात ऐं ह्रींवाग्वादी स्वाह नसा मे दिव्य स्वाहा चौष्टम सदा ओ श्रीं ह्रीं ब्र ब्रह्मयी सदा सदात ऐ मिकाक्षर मंत्रो मम कंठम सदात ओ श्रीं ह्रीं पात मे ग्रीवांस्कंधौ मे श्री सदात ओं ह्रीं स्वाहा वक्षा सदावत ओं ह्रीं विद्याय स्वाहा मे पातुनाद्याय स्वाहा मे पातना ओं ह्रीं क्लीं बाण्डेस्वाहे ममहस्तौ सदावतो ओं सर्वणात्काय स्वाह पादुग्व स ओं वागधिष्ठातृदेव्यवाह सर्व सदावत ओं सर्वकसीण्य स्वाहा प्राच्या सदावत ओं सर्वजीवाग्रभाषि स्वाहाधिश्रक्षत ओं ऐं ह्रीं क्लीं सरस्वत बुद्धजन्यवाह सत्त मंत्रजो दक्षिणेमा सदावत ऐं श्रींत्रो मंत्रो नैरीदावत ओम अयम जग्रवासिने स्वाहा माम वारुणो वत ओम सर्वाम्बिकाये स्वाहा वायब्भे माम सदा वतो ओम अयम श्रीं क्लीम गदवासिने स्वाहा मामुत्तरी उत्तरी वतो ओम अयम सर्वशास्त्रवासिने स्वाहा शान्याम सदा वतो ओम ऋम सर्वपूजिताये स्वाहा चोर्धम सदा वतो ॐ ह्रीं पुस्तकवासिन्यै स्वाहाधो मां सदावतो ॐ ग्रन्थबीजस्वरूपायै स्वाहा मां सर्वतो वतो इति ते कथितं विप्रा ब्रह्ममन्त्रौघविग्रहम् इदं विश्वजयं नाम कवचं ब्रह्मरूपकं धर्मवक्त्रात् पर्वते गन्धमादने तौ स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्चविधिवत् वस्त्रालङ्कारचन्दनै प्रणम्यादण्डवद्भूमौ कवचं धारयेष् पञ्चलक् छ जपे नैव सिद्धं तु कवचं भवेत् यदि सा सिद्धकवचो बृहस्पतिसमो भवेत् कवीन्द्रश्च त्रैलोक्यविजयी भवेत् शक्नोति सर्वं जेतुं च कवचस्य प्रजा दतः इदं च कण्डशाखोक्तं कवचं कथितं मुने स्तोत्रं पूजाविधानं च ध्यानं च वन्दनं शृणु जय जय श्रीमद्देवि भागवते महापुराणे अष्टादशसहस्रां संहितां नौमस्कन्धे सरस्वतीस्तोत्रपूजा कौचादिवर्णनं नाम चतुर्थ्याय अथ पंचमोध्याय द्वारा भगवती सरस्वती की स्तुति श्रीनावाच वाग्देवतावन शूयता महामुन महामुनवल्यो ये नुष्टावता पुरा गुरुसापाच स मुनिहत बभूव तदा जगाम दुखाथ रविस्थन संप्राप्य तपसा सूर्य लोलार्के दृष्टिगोचरे तुषा व सूर्य शोकना च मुहुर्मु सूर्यास् पाठयामा च वेद वेदंगमीश्वरा उच स्तौ बाग्देव भक्त चमृति हे हेतव तमीक् नाथेप्यंतर्धनम चकारस मुने स्नाता चुषा वक्तिनम्रत्मकंधरा याज्ञवल्क उवाच कृप कुर जगन्मातर्मा हत गुरुषापास्मृति भ्रष्टं विद्याहीनं च दुक्कितं ज्ञानं देस्मृतिं विद्यां शक्तिं विशिष्य प्रभोधिनें ग्रंथकर्तृत्त्वशक्तिं च सुशिष्यं सुप्रतिष्ठितं पृथ्वीवां सत्सभायां च विचा रक्षमतां सुवां लुप्तं सर्वं दैव्ययोगान नवीभूतं पुनः करो यथांकुरं भस्मनी च करोति देवता पुनः ब्रह्मस्व परमा ज्योति सनातनी देवी या तस्य तस् नमो नमः नम विसर्गबिंदुमासु तद्धिष्ठात्री या देवी तस्य नित्य नमो नमः स्वरूपा सा देवी या विना प्रसंख्यावान संख्या कर्म न शक्य से कालसख्या त्यौ नमो नमा भ्रम सिद्धांत तस््य नमो नम स्मृतशक्तिशक्ति बुद्धिशक्तिस्व रूपिणी प्रतिभाकनाशक्ति तस् नमो नम सनत्कुम ब्रह्म ज्ञान प्रक्षत्र वै बभूव वत्सो सिद्धांत कर्म्शम तम भगवात्मा श्रीकृष्ण ईश्वर उवाच सत्ता वाणी मिषा प्रजापते सचतुष्टावता ब्रह्म चाजया पर चकार तत्दे नदा सिद्धातम यद्यन पप्रक्ष ज्ञान में वसुंधरा बभूवमुक वत्सोपे सिद्धांत कर्म्षम तम सचतुषावंत्रस्ता कश्यपाग्ञया ततचकार सिद्धांत निर्मल भ्रम दु भजनम व्यासापुराणसूत्रम च पृक्ष यदा मौनीभूतश्च सस्मार तामेव जगदम्बिकां तदा सिद्धान्तं तद्वरेण मुनीश्वरा सम्प्राप्य निर्मलं ज्ञानं ब्रमान्ध्वंसदीपकं पुराणसूत्रं श्रुत्वा च भ्यासा कृष्णकलोद्भवा तां शिवाम्बे दद्यौ च सतवर्षं च पुष्करे तदा वरं प्राप्य सत्कवीन्द्रो बभूवः तदा वेदविभागं च पुराणं च चकारसा यदा महेन्द्रा पप्रक्ष तत्त्वज्ञानं सदा शिवं क्षणं सञ्चिन्त्य तस्मै ज्ञानं दधौ विभो शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वरसहस्रं च सत्त्वां दद्यौ च पुष्करे तदा तत्त्वो वरं प्राप्य दिव्यवर्षसहस्रकं उवाचशब्दशास्त्रं च तदर्थं च सुरेश्वरम् अध्यापिताश्च ये शिष्या यैरधीतं मुनीश्वरैः ते च तां परिसञ्चिन्त्य प्रवर्तन्ते सुरेश्वरीं त्वं पूजिता च मुनीन्द्रैर्मनुमानवै दैतेन्द्रैश्च सुरैश्चापि ब्रह्मविष्णुशिवा दिवि जडीभूता सहस्रा च पञ्चभक्त्रश्चतुर्मुखा यां स्तोतुं किमहं स्तौमि तामे काश्येन मानवा इत्युक्ता याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरा प्रणनाम निराहारो रुद च मुहुर्मुहुः ज्योतिरूपा महामाया तेन दृष्टाप्युवाच तं सुकविन्द्रो भवेत्युक्ता वैकुण्ठं च जगामः याज्ञवल्क्यकृतं बाणीस्तोत्रमेतत्तु यः पठेत् स कविन्द्रो महावाग्मी बृहस्पतिसमो भवेत् महामूर्खश्च दुर्बुद्धिर्वर्षमेकं यदा पठेत् स पण्डितश्च मेधावी सुकविन्द्रो भवेद् ध्रुवम् इत देवी भागवती महापुराणे अष्टादशा संगीता नमस्क याज्ञवल्क्य कृतम सरस्वती वर्णनम नाम पंचमोध्याय श्रीदेव्यार्पणम अस्तु वीडियो को लाइक शेयर सब्सक्राइब करें नित्य प्रति आपको वीडियो प्राप्त हो इसके लिए घंटी वाले निशान का भी स्पर्श करें श्रीजगदंबि नमः